सदा बालरूपापि विघ्नाद्रिहंत्री महादंती वक्त्रापि पंचास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधा मे विधत्तां श्रियं कापि कल्याणमूर्तिः। नमस्काराः। परोपकार पद्धतौ अद्य चतुर्थः श्लोकः। अयमपि बहु प्रसिद्धः एव। व्यापार भेदेन गुणभेदः जायते इति श्लोकेस्मिन् कविः वदति। व्यापारतारतम्येन पुरुषाणां गुणेपि तारतम्यं भवति। पुरुषाणां व्यवहारानुसारं उत्तमत्वं मध्यमत्वं अधमत्वं च भवति इति बोधयति। श्लोकं पठामः। येते सत्पुरुषाः परार्थघटकाः स्वार्थान् परित्यज्य ये सामान्यास्तु परार्थमुद्यमभृतः स्वार्थाविरोधेन ये ते मीमानुषराक्षसाः परहितं स्वार्थाय निघ्नन्ति ये ये तु घ्नन्ति निरर्थकं परहितं ते केन जानीमहे। पुनः येते सत्पुरुषाः परार्थघटकाः स्वार्थान् परित्यज्य ये सामान्यास्तु परार्थमुद्यमभृतः स्वार्थाविरोधेन ये ते मीमानुषराक्षसाः परहितं स्वार्थाय निघ्नन्ति ये ये तु घ्नन्ति निरर्थकं परहितं ते केन जानीमहे। छेदं कुर्मः। येते सत्पुरुषाः पर अर्थ घटकाः स्वार्थान् परित्यज्य ये सामान्याः तु पर अर्थम् उद्यम भृतः स्वार्थ स्व अर्थ अविरोधेन ये ते अमी मानुष अक्षसाः परहितं स्वार्थाय निघ्नन्ति ये ये तु घ्नन्ति निरर्थकं परहितं ते के न जानीमहे। अन्वयः। सुलभः अन्वयः एव। ये स्वार्थान् परित्यज्य परार्थघटकाः ते येते सत्पुरुषाः सन्ति इति प्रथमं वाक्यम्। अर्थात् किम्? एतावत्पर्यन्तं पद्धतावस्याम् इदमेव उक्तं किल यत् सन्तः स्वभावतः एव परोपकारं कुर्वन्ति, अप्रार्थिताः एव कुर्वन्ति, तत्र तेषां स्वार्थलाभः ईषदपि न भवति। तादृशाः जनाः एव प्रथमे वाक्ये उच्यन्ते, ये स्वार्थान् परित्यज्य स्वार्थान् त्यक्त्वा परार्थघटकाः भवन्ति, परार्थं साधयन्ति, कारयन्ति, तादृशाः सत्पुरुषाः भवन्ति। सत्पुरुषाः इति कथ्यन्ते, ते सज्जनाः, ते विरलाः, अत्यन्तं दुर्लभाश्च इत्यपि ध्वन्यते। द्वितीयाः भवन्ति सामान्याः, ये तु स्वार्थ अविरोधेन परार्थम् उद्यमभृतः ते सामान्याः भवन्ति। साधारणाः प्रायेण ये लोके अधिकतमसङ्ख्यायां लोके दृश्यन्ते ते सामान्याः भवन्ति, कामन् मेन् इति वक्तुं शक्यते। परन्तु अयं कामन् मेन् तु भर्तृहरेः कालीनः कामन् मेन्, अस्माकं गणना तस्मिन् गणे भवितुमर्हति वा इत्यपि विचारणीयमेव। परन्तु पश्यन्तु, स्वार्थ अविरोधेन स्वात्मनः आशानाम् अविरोधेन परार्थम् उद्यमभृतः, अर्थात् परेषाम् आशानाम् अर्थानां साधनार्थम् उद्योगधारिणः एते भवन्ति। उद्योगभृतः भवन्ति इत्यस्य उद्योगधारिणः भवन्ति, अर्थात् परेषाम् उपकारम् एतेऽपि कुर्वन्ति। परन्तु कदा कुर्वन्ति? यदा एतेषां स्वात्मनः आशानां विरोधः न भवति तादृशे काले कुर्वन्ति, तादृशे समये उपकारं कुर्वन्ति, अथवा
यथा एतेषां आशानां विरोधः न भवेत् तथा कुर्वन्ति। ते सामान्याः मध्यमाः इति कथ्यन्ते। तृतीये वर्गे भवन्ति मानुषरक्षसाः, ये स्वार्थाय परहितं निघ्नन्ति ते अमी मानुषरक्षसाः इति कथ्यते। ये स्वार्थाय, ये आत्मनः कामानां साधनार्थं परहितं निघ्नन्ति, परेषां हितं नाशयन्ति ते भवन्ति मानुषरक्षसाः, मानुषरूपेण वर्त मनुष्यरूपेण वर्तमानाः राक्षसाः, मानुषशब्दवाच्याः अतिक्रूराः राक्षसाः, ते सर्वेऽपि अधमाः एव इति भावः। चतुर्थे वर्गे पतन्ति अनन्तरम् उच्यमानाः, अन्ते उच्यमानाः चतुर्थाः तु, ये तु निरर्थकं परहितं घनन्ति ते के इति न जानीमहे इति कविः वदति। दुःखितो भूत्वा एवं वदति, लोके ईदृशाः जनाः अपि दृश्यन्ते ये परहितं निरर्थकं निघ्नन्ति, किमपि प्रयोजनं विनैव परहितं घनन्ति। परहितनाशेन एतेषां किमपि प्रयोजनं नायाति तथापि कुर्वन्ति, किमर्थं कुर्वन्ति न जाने, विनोदार्थं नाशयन्ति वा कदाचित् न जाने। तादृशाः जनाः ते के न जानीमहे, ते कीदृग्भूताः इति न जानीमहे, ते परमाधमाः परमनीचाः इति भावः। श्लोकस्य वृत्तं किं? शार्दूलविक्रीडितं। पदानि पश्यामः चेत् अत्र प्रायेण सुलभानि। परार्थघटकाः इति पदं स्वीकुर्मः, परार्थस्य घटकाः, परार्थघटकाः भवन्ति, परार्थसाधकाः। उद्यमभृतः इत्यस्ति, उद्यमभृतः, उद्यमं बिभ्रति इति उद्यमभृत्, ते उद्यमभृतः। अनन्तरम् अमी इति पदं दृश्यते, अमी इति अदस् इति सर्वनामपदं वर्तते, तस्य अदस् शब्दस्य पुल्लिङ्ग पुल्लिङ्गे प्रथमा विभक्तौ बहुवचने रूपं भवति अमी इति। असौ अमु अमी इति भवति। अनन्तरं घनन्ति निघ्नन्ति दृश्यते। हन् धातोः लट्लकारे प्रथमपुरुष बहुवचने घनन्ति इति रूपं भवति। अत्र धातुः तु हन् इति। अस्तु, विरमामि।